ग्रहों से होने वाली पीड़ा का निवारण करने के लिए इस स्तोत्र का पाठ अत्यंत लाभदायी है। इसमें हर ग्रह के क्रम अनुसार एक एक श्लोक के द्वारा पीड़ा दूर करने की प्रार्थना की गई है। धन प्राप्ति, सफलता, आरोग्य, बुद्धिमता, एकाग्रता और समृद्ध जीवन की प्राप्ति हेतु इस स्तोत्र का जाप प्रतिदिन एक बार अवश्य करें। ऐसा करने से नवग्रह शांति होती है और जीवन सुखमयी होता है। कुसुमसङ्काशम् काश्यपेयम् महाद्युतिम् तमोरिं सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभम् क्षीरोदार्णवसम्भवम् नमामि शशिनं सोमम् शम्भोर्मुकुटभूषणम् धरणीगर्भसम्भूतम् विद्युत्कान्तिसमप्रभम् कुमारम् शक्तिहस्तम् च मङ्गलम् प्रणमाम्यहम्। प्रियङ्गुकलिका श्यामम् रूपेणाम् प्रतिमम् बुधम् सौम्यम् सौम्यगुणोपेतम् तम् बुधम् प्रणमाम्यहम्। देवानाम् च ऋषीणाम् च गुरुम् काञ्चन सन्निभम् बुद्धिभूतम् त्रिलोकेशम् तम् नमामि बृहस्पतिम्। हिमकुन्दमृणालाभम् दैत्यानाम् परमम् गुरुम् सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम्। नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामार्तण्डसम्भूतम् तम् नमामि शनैश्चरम्। अर्धकायम् महावीर्यम् चन्द्रादित्यविमर्दनम् सिंहिकागर्भसम्भूतम् तम् राहुम् प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रम् रौद्रात्मकम् घोरम् तम् केतुम् प्रणमाम्यहम्। इति व्यासमुखोद्गीतम् यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नः शान्तिर्भविष्यति। नरनारी नृपाणाम् च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यम् अतुलम् तेषाम् आरोग्यम् पुष्टिवर्धनम् ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवाः ताः सर्वः प्रशमम् यान्ति व्यासो ब्रूते न संशयः। इति व्यासविरचितम् नवग्रहस्तोत्रम् सम्पूर्णम्। ओ। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन सविता रथेन देवो याति भुवना विपश्यन्। अग्निम् दूतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम्। येषामीशे पशुपतिः पशूनाम् चतुष्पदामुत च द्विपदाम् निष्क्रीतोऽयम् यज्ञियम् भागमेतुरायस्पोषा यजमानस्य सन्तु। ॐ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गथे। अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षती। एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन्। ॐ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः। ॐ अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुम् सिजिन्वती स्योना पृथिवि भवानृक्षरा निवेशनी यच्छा नः शर्म सप्रथाः क्षेत्रस्य पतिना वयगुम् हितेनेव जयामसि। गामश्वम् पोषयित्वा स नो मृडातीदृशे। ॐ अधिदेवता प्रत्यधिदेवता सहिताय अङ्गारकाय नमः। ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरम् युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुम् सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा। ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः। ॐ बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्च वसर्त प्रजात तदस्मासु द्रविणन्धेहि चित्रम्। इन्द्रमरुत्व इह पाहि सोमं यथा शार्याते अपि सुतस्य तव प्रणीति तव शूरशर्मन्नाविवासन्ति कवयः सुयज्ञाः। ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुध्निया उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विवः। ॐ अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः। ॐ प्रवः शुक्राय भानवे भरध्वम्। हव्यम् मतिम् चाग्नये सुपूतम्। यो दैव्यानि मानुषा जनो गुंषि अन्तर्विश्वानि विद्मना जिगाति। इन्द्राणी मासु नारिषु सुपत्नीमहमश्रवम्। न ह्यस्या अपरम् च न जरसामरते पतिः। इन्द्रम् वो विश्वतस्परिहवामहे जनेभ्यः। अस्माकमस्तु केवलः। ॐ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः। ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये। संयोरभिस्रवन्तु नः। प्रजापतेन त्वदेतान्यन्यो विश्वजातानि परिता बभूव। यत्कामास्ते जुगुमस्तन्नो अस्तु वयज्ञस्यमपतयोरयीणाम्। इमं यमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविदानः। आत्वा मन्त्राः कविशस्तावहन्तेन राजन् हविषा मादयस्व। ॐ अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः। ॐ कया नश्चित्र आभुवदूती सदा वृधः सखा। कया सचिष्ठया वृता। आयम् गौः पृश्निरक्रमीदसनन्मातरम् पुनः पितरम् च प्रयान्त्सुवः। यत्ते देवे निर्हृतिराबबन्धदामग्रीवास्वविचर्त्यम्। इदम् ते तद्विश्याम्यायुषो न मध्यादथा जीवः पितुमद्धि प्रमुक्तः। ॐ अधिदेवता प्रत्यधिदेवता सहिताय राहवे नमः। ॐ केतुम् कृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्भिरजायथाः। ब्रह्मा देवानाम् पदवीः कवीनामृषिर्विप्राणाम् महिषो मृगाणाम् श्येनो गृध्रानागस्वधितिर्वनानागुम् सोमः पवित्रमत्येति रेभन्। स चित्रचित्रम् चितयन्तमस्मे चित्रक्षत्रचित्रतमम् वयोधा। चन्द्रम् रयिम् पूर्वीरम् बृहन्तम् चन्द्र चन्द्राभिर्गृणते यूवस्व। ॐ अधिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः। आदित्यादिनवग्रहदेवताभ्यो नमो नमः।